श्री महाकाल भैरव सहस्रनाम। ओम महाकालो महादेवी महाकायो महातपः मत्तो महेश्वरो मौनी महादेवी महाप्रियः महायोगी महाकर्मा महाभूतो मृदो यमः मायो मनोमयो मान्यो महानीतिर्महागतिः मरुन्महर्षि अध्यस्थो महाव्याधो महाद्युतिः महामतिर्महाभूतिर्महूतिर्ममाश्रयः महान् महात्मा मूर्धन्यो मुनीन्द्रो मधवापतिः माग्रहो मार्गगो मार्गी मृगव्याधो मृगप्रियः मृताधारो महामूर्ति महामायो महोत्कटः महारुद्रो महागर्तो महानीतिर्महामतिः मदो मोदो महामादा महासत्तो महामनः महोषधोर्महासिद्धिर्मरीचिर्महिमामयः मंगल्यो मंगलो मायी मुंडमाली मनोजवः महापट्टर्महात्यागी महाकाशा महाबलः महाशनो महाकाल्यो महागर्भो महाधनु महेश्वासो महोभर्ता महावीरो महाभुजः मेखली मधुरो मुंडो मखकर्ता मरवाययाः माता महो मातरिश्वा मधुरो मधुरप्रियः महोत्सहो महानेता मन्युमत्तो महोव्यमः महोत्साहो महावर्तो मल्लो मलनाशनः मातृप्रियो मातृवरति मातुरो मरुतापतिः मरुत्सखो मारिरिपुर्मारज्ञो मारभञ्जनः मधुहा मधुम्रन्मेद्धो मेध्याशी मखे क्रंजतः यमो यामो यमपतिर्यज्ञो यज्ञविवर्धनः योगी यज्ञेश्वरी यज्वा यज्ञेस्तु योगनीयतिः मायावरो यदुर्युक्तिर्कृतयुक्ति साधनः यति यति प्रियो युगमो युगपद्यामिनी प्रियः यज्ञभुक् यज्ञकृत्यज्ञो यदुनाथो यशः प्रदः योगांगो योगसारंगो योग्यो यक्षपतिः पतिः योगचार्यो योगगम्यो युगमो युगसचरो यशः रुद्रो रत्नेश्वरो रौद्रो रोगरेयोगेश्वरो रुचिः रम्यो रणप्रियो रुष्टो रोषः रोषवर्धनः रणश्रेष्ठो रथो रामो पाटुरात्रिचरो रुचिः रोगः रोगकृद्रोगी रम्यो रस्यो रसप्रियः रयो राजेश्वरो राजा राजो रामेश्वरः रास्मिमाली रुचिधरो रोचनो रसदो रसी रसप्रियो रसावासो राजीवनयनो रघुः रक्षकनो राक्षसाहारो रुधिरौधप्रियो रथः रुचिरो रुचिरावासो रुचिकृद्दुचिराङ्गदो लम्बो लघुर्लोहिताक्षो लीलाब्धिर्ललिता सखः ललाटाक्षो लोककन्दो लक्ष्मीर्लक्ष्मीपतिर्लताः लीलाविलासी लोलाङ्गे लीलाक्षो लोकवर्धनः लोकबन्धु लोकनाथो लक्ष्मणो लक्ष्मणप्रियः लोकमाया लोलजिह्वो ललितो लोललक्षणः लावण्यललितो लास्य प्रियो लीलाविभूषणः लुब्धो लम्बोदरो लोक्यो लोकस्वामी लशान्यतिः वैद्यो वरीयान् वरदो विद्वान् विद्याविशारदः विश्वामरेश्वरो विश्ववेद्यो वेदपर्विभुः विश्वनाथो विश्वमूर्तिर्विश्वक्रद्धिस्वेवर्धनः विश्वाधारो विश्वगम्यो विश्वभुग् विश्वसाधनः
विरूपाक्षो विश्वरूपो वागीशो वृषमध्वजः वेदान्तवेद्यो विद्येशो वेदाङ्गो वेदविदुद्विभुः विबुधो विजयो वर्णी वर्णास्त्रं गुरुर्वसुः विश्वकर्मा वसुमना व्यालभ्रद्विद्रोमच्छविः विशिष्टो विजयो वादी विश्वकर्मा वृषा कपिः वैद्यो वेदवपुः वामदेवो विमोचकः विश्वारभ्यो विश्वश्रव्य व्यासो विजितात्मा व्यपोवसि वीरभद्रो वीरसेनो वीराशनविधिविधः व्यवसायो व्यवस्थानो वीरचूडाम विराट विश्वदेहो बालीबल्यो विरामो वसुदोबरः विद्वत्तमो वरुरुचिर्वेद्यो वाचस्पतिर्वपुः विरोचनो वीतभयो विशुद्धो विमलोदयः वैवस्वतो विश्वगोप्ता विभूतिर्विगतज्वरः वसिष्ठो विश्वः विश्वौ विश्वकर्त्रा वसुपति विश्वामित्रो विश्वसाहो वीरोद्भूतिर्विदारणः विश्वावासो वज्रहस्तो वज्ररूपो वसुस्रवाः विरूपो विकृतो वेगी विपाकी विश्वकारकः वीरोत्पत्तिर्वरसखो व्यक्ता व्यक्तो विशाम्पतिः विरूपो विकृतो वाग्मी विरञ्चिर्विष्टरस्रवाः विचक्षणो विश्वगर्भो विदुधाग्रकरो विचक्षणो विलोमाक्षो विरूपाक्षो ब्रकोदरः वसन्तो वित्ततो वित्त वृषदो विक्रमोत्तमः वृषदो विक्रमो वैद्यो विश्वविभूषणः विषमस्तो विविक्तेस्थो विविक्तो विश्वभावनः विद्याराशिवशिष्टो गो विश्वनाथो विपात्क्रियः शृङ्गी सर्वशिवः शम्भु श्रीकण्ठः श्रीनिधिः समः शमनः शोभनः शूली शूलशान्ता शिवशङ्करः शङ्करः शोभना शुद्धा शुद्धारभ्यः शुद्धविग्रहः शाखा शङ्खशनिः श्रीधः श्रीगर्भः शरणप्रियः श्रव्यः शरण्यः शान्तात्मा श्रुताग्रिश्रुतिवत्सलः श्रुतिप्रियः श्रुतिगतिः श्रुतिज्ञः श्रुतिमान् श्रुतः खड्गखड्गलः षष्ठः खड्गः खड्गमुखवल्लभः सहस्रार्ची सप्तजिह्वा सहस्राक्षः सहस्रपात् श्यामवेदः सोमरतः श्यामवृत्तः सनातनः सदाशिवः सदात्सर्वः सम्भाष्यः स्वाश्रमः सः सुवर्णः सर्वलोकेशः सूर्यः सर्वेश्वरः स्रुहत वारितभुक्सुग्रः स्वास्तिः स्वस्तिकः स्वतिभूसुधा सम्भाव्यः सम्भवः सत्त्वः सत्त्वः सत्यज्ञः सत्यसङ्गरः शरवावाशः सुराधीशः सन्तोषः सम्प्रतः शः सर्वादिसिद्धिदः सिद्धः सुवीरः सर्वलोकधृक् संसारचक्रकृत्सारः संसारः सर्वसाधनः सुशरण्यः सुरगणः सुब्रह्मण्यः सुधानिधानिधि सम्राट सुखेन सर्वांशु स्वाधिष्ठानं सतां गतिः संवत्सरः सर्वहारो संग्रामः सागरप्रियः समर्थः सर्वदिक्स्वस्थः सर्वावासासुरारी सुवृद्धात्मा सुप्रतीकः थमृष्टः सप्ततिः शमः शब्दो नो सुगतः स्रगवा शारथी सदसन्मयः सर्वदेवमयः सोम सर्वशास्त्रप्रभञ्जनः सुखानिलः सुप्रपन्नः सुखनासिकः सर्वदेवोत्तमः सेते सर्वभूतमहेश्वरः सुकुमारः सुराध्यक्षः सुराभीष्ट सुलोचनः
श्यामगानप्रियः सामः सामगः सप्तसङ्गरः शरवावाशः श्रुतस्रष्टा सत्यव्रतपरायणः स्वर्गतः शकलः स्वर्गः सर्वस्वनमयः स्वनः सर्वाधारा सुराहारा सुरातृप्तः सुरामयः सुराधारा सुरापूज्यः सुरहेतुः सुराकरः सदानन्दः सुप्रकाशः सरसः सारसप्रियः स्तोत्रस्तोप्रियस्तोता सुनिष्ठः सुरतप्रियः सुरतासनसन्तुष्टः सुरताधारतत्परः सुरतप्रवणः सूर्यः सूर्यमण्डलमध्यगः साधुः साधुप्रियः साध्वी पतिः साधनसाधितः सम्भूतिसागरगतिः साङ्गः सन्तान्नदः सखा शापकः सङ्गीतकरः शमरः समरप्रियः सप्तजिह्वा सहस्रार्ची सप्तार्चिः सप्तवाहनः सात्विकः सर्वजित्सत्यः सर्वसंसारसारथिः सप्ताचलमुनीसानः सृष्टिस्रष्टास्तव प्रियः स्थूलसूक्ष्मः सदा दृष्टिः सहस्रार्कप्रकाशकः सहस्रदन्त्रः सन्धाता सारमेयानुगः स्वभूः संवृतः संवृतः शौरिः सदा तुष्टः सदोद्धतः हर्षणो हेषणो हर्षि हरो हंसो हरिप्रियः हयमांसप्रियो हृष्टो ऋषिकेशोर्हयाकृतिः हेतुप्रियो हेतुगम्यो हेतुर्हेमप्रियो हविः हालाहलधरो हारी हनुमानहारके बरः हठी हठप्रियो हुण्डो हुण्डमासनप्रियः हालापानरतो हन्ता हस्तिमांसासनो हुतः भ्रेषणक्रद्धस्ति हन्ता हस्तिपकोहली ह्रीं पतिः ह्रीं निधिः ह्रीं सो ह्रीं सको ह्रीं निषेवितः हौङ्कारै छत्रया छत्री छत्रज्ञः क्षेत्रगाच्छमि क्षोणाधारः क्षेमनाथः छया क्षोणीधराश्रयः छपानाथघरः क्षत्ता षड्देशः छपाकरः क्षत्रियः क्षत्रियाधीशः क्षमाः क्षयीमः क्षयङ्करः क्षत्रियाच्छजतौः क्षयकृच्छयवल्लभः अनन्तो अनन्तगमनो अनन्ताक्षो अनन्तशासनः अनादिरतुलो चिन्त्यो अव्ययो व्ययवर्जितः अवधूतो वटस्थानी अनन्त्योद्भुजविक्रमः आनन्दयात्मवानाद्य आदित्याद्येश्वरेश्वरः अनेकरूपो अनन्तस्त्री रादिदेवो रामेश्वरः अर्यप्रियो क्षीणः आशावाधारयादिमः ईश्वरो बसरीशानः इन्दुरिन्द्रायलापतिः उग्र उग्रा उग्र उच्च उच्च उच्चः स्रवा उदक ऊर्ध्वपाटुत्तम गतिः ऊर्ध्वं गोर्ध गतिर्मतिः उद्यानवासी सुरसः क्रूरुद्र जनप्रियः कुलप्रियः कुलधरा कुलाद्धारा कुलेश्वरः कुलाचार्यकरः कार्य कुलाचारः प्रवर्तकः कौलव्रतधरा कूर्मः कामी केलिप्रियः क्रतुः कलाधरा कण्ठकालः कूटस्थः कोटराश्रयः करुणः करुणावासः करुणामृतवारधिः कृतिकृतज्ञः कृत्यावान् कौतुकी कालिकापतिः करी चर्मधरा करमी करणं करुणाकरः कृष्णः कृष्णप्रियः कृष्ण राध्या कृष्णकुलान्तकः कूटस्थः कूटकावासः कर्मठः कर्मठप्रियः कठिनः कोमलकर्ण कण्ठभाषा कलेश्वरः करालमालीकालज्ञः रतकौतुकमङ्गलः कन्याकुलपतिः कन्या नाथः कन्याकुलाश्रयः खङ्गधरा खञ्ज खमतिः खगतिः खगः
खलन्वः खलयः ख्यातः ख्यातिमान् खेचरी प्रियः गगो गौरीपति गीता गोत्रेशी गौतमप्रियः गणो गणेश्वरो गण्यो गुणी ज्ञानप्रियो गतिः ज्ञानगम्यो गदो गौरो गिरीशो गौरवेश्वरः गालभो गर्तसदनो गन्धर्वो गन्धवल्लभः गन्धर्वाधिपतिर्येमो गीष्पति गरुडध्वजः गोपति गोसवो गात्ता गायत्री गणतत्परः गोप्रचारो गणधरो गणेशो गणवल्लभः गद्यप्रियो गद्यगम्यो गुरुगम्यो गुरुधरः गूढकर्मा गूढधर्मा गुप्तो गुप्तमतः प्रियः गंगाधारो गवांगुप्ता गूषभो गूरशेश्वरः घंटानादप्रियो धर्म घंटाया निर्घटोदरः घटाधारो घटावासु धनदाद्देन गर्जितः अंगदो गंधरो गोगी पिंगाक्षा श्रृंखलाधरः चंडी चंडप्रियश्चित्त चौरश्चौरपतीश्वरः चारुवेगश्चारुगतिश्चायांगश्चारुभूषणः चर्मवासश्चन्द्रचूड चिन्ताग्नश्चिन्तितप्रदः चिरायुश्चण्डिकासखः चितावासश्छिन्नरूपश्छलज्ञश्छलनिग्रहः छादनश्रेदनश्छन्दाश्छन्दचारी छलप्रियः छाङ्गमासंप्रियच्छागश्छिन्नारी छिन्नबन्धनः छेदकच्छेदकरच्छेकी छदेशद्यं वल्लभः छादनच्छदनच्छदं छन्दो भृत्ति विशारदः जया जयन्तो जय क्रज्जयदो जय वर्धनः जया सखो जय प्रेस्यु सुजितं काशी जितेन्द्रियः जृम्भारि जृम्भरो जृम्भि जीवातुर्जीवनप्रदः जलधिर्जलदो जात्नु जितो जीनो जगत्पतिः जातु कर्णो जटाधारी जन्म मृत्यु जरातिगः ज्यायानवे जिष्णुर्जिष्णुतो रातिं जीवा जीवोज्जलोदरः जोषीज्जाय प्रदोज्जोषो जोषजोज्जोषवर्धनः घात्करोर्गर्गशी गङ्गाष्टङ्करोटनः टीका टीकाकरठायी ठसरूपोठयाश्रयः दिनप्रियो डाकनीशो डामरोड्डमरुप्रियः दुण्डीठैकनकृद्धङ्क धारो सुण्डोज्जजासनः तरुणस्तरुणीर्नाथ रत्तीर्थस्तीर्थाश्रयोमापान् तीर्थज्ञ रत्तीर्थ कृत्तीर्थातीर्थदस्तीर्थवल्लभः तीर्थतप्तिस्तीर्थभ्रष्टस्तमोनासस्तमाश्रयः तोयदस्तपनस्तायीस्तृप्तालीरसनप्रियः तारस्तेजो निधिस्तोत्र स्तोमरस्तोमरायुध तीर्थदण्डी ददोहप्तूर्धरो दारुणाकृतिः दुर्गो दुर्गप्रियो दीप्तो दुर्गः दुर्गरक्षकः देवदेवो देवपूज्यो देवेन्द्रो दूरदर्शनः दोषज्ञो दोषदो दोन प्रियो दण्डीश्वरो दमः दयालुर्दम्भदमनो देवपूज्यो दमव्रतः धर्मप्रियो धनाध्यक्षो धनदो धान्य भुक्रधनो धीरो धीराधरो धारा धरो धेयो धुरन्धरः धृतिर्धैर्यध्वजी धाता नयो नेता नमस्कृतः नारायणसुखोन्यासो नोतिमान्नीतिवर्धनः नृसिंहधैर्यदमनो निद्वद्धो निरपद्रयः नागरूपो नागधरो नरो नरो नरकजिन्नपः
नारीशको नादगम्यो नादो नादविवर्धनः नायको नारदो नप्ता नैर्नेष्टा नाट्यनायक नदीसयो नदीनाथो नन्दनो नन्दिवल्लभः नर्मदा वाससन्तृप्तो नरमज्ञो नूतनो नभः पदुः पातालनिलयः पूरनः प्रेतवाहनः प्रेताशनगतः प्रेतभुक्पवनाशनः पिण्डशरपो पिण्यगतिः पण्डितः पल्लवायणः पुराणः पुण्यगमनः पुण्यवाशपरायणः पदातो परमप्रीतः प्रायोक्ता प्रणवः प्रभुः प्रत्ययः पानपः पाता पुरुषः पुरुषेश्वरः परजन्यः पार्वतीनाथः पशुनाथः प्रजापतिः फेत्कारः फेरवीनाथः फूत्कारः फलदः फलः फेनपाः फणिभ्रद्धेतु बण्टुबालो बलाश्रयः ब्रह्माण्डभेदनो ब्रह्म ब्रह्मभुक् ब्रह्मवर्धनः ब्रह्मण्यो ब्रह्मणो ब्रह्मो ब्रह्मभुक् ब्रह्मसररिः बन्धग्नो बन्धः बीजं बहुक्रद्रुः भग्बलिः विप्रप्रियो विप्रसखो विप्रेषो वित्तयो वशुः भगो भर्गो भृगुर्भृङ्गी भव्यो भीमो भयङ्करः भङ्गास्वादो भूतनाथो मालाक्षोर्भूतिभूषणः भद्रे स्वपो भद्रगतिर्भानुर्भद्रध्वजो भवः भगप्रियो भगवासो भगभूर्भगयूषणः फलश्रुति इति नाम्ना दशशतं महाकालस्य तद्दनं पुत्रारोग्यधनं प्रीतप्रदं विजयवर्धनं सर्वदुष्टप्रशमन सर्वव्याधिविनाशनम् एककालं दुकालं वा विकालं श्रद्धवाग्वितः यः पठन् यतः शुद्धः सर्वान् कामान् वाप्नुयात् पूजान्ते चापि होमान्ते जयान्ते च पठेदिदम् पुरश्चरणमेतस्य सतावृत्तिरिवोच्यते महाकालसमो भूत्वा योजयेन्निशे निर्भयः यशः कामान् वाप्नोति मानसान्नात्र संशयः निशायां भूमिकामश्च षण्मासं यो जपेत् सुधोः प्रतिकृत्या विनाशाय जपेदेतत्क्षणत्रयं मासत्रयं जपेन्नित्यं निशिनिश्चलधि स्वयं पुत्रान् धन तथा दारान् प्राप्नोत् पुत्र न संशयः कारागृरहेतु निनडेर्बद्धः कपटिभिर्छाळः पठन्निर्ददिवत्रात्रं सर्वान् कामान् वाप्नुयात् यं यं कामयते कामं तं तं प्राप्नोति निश्चितम् इति श्रीशिवागम कल्पे महाकालसहस्रनाम स्तोत्रं सम्पूर्णं श्रीमहाकालाय नमः।